ॐ नमो भगवते वासुदेवाय। मैत्रेय उवाच त एवमुत्सन्नभया उरुक्रमे कृतावनामाः प्रययुस्त्रिविष्टपम् सहस्रशीर्षापि ततो गरुत्मता मधोर्वनन् भृत्य दिदृक्षया गतः। स वै धिया योगविपाकतीव्रया हृत्पद्मकोशे स्फुरितं तडित्प्रभम् तिरोहितं सहसैवोपलक्ष्य बहिस्थितं तदवस्थं ददर्श। तद्दर्शनेनागतसाध्वसः क्षिताववन्दताङ्गं विनमय्य दण्डवत् दृग्भ्यां प्रपश्यन् प्रबिबन्निवार्भकश्चुम्बन्निवास्येन भुजैरिवाश्लिषन्। सतं विवक्षन्तमतद्विदं हरिर्ज्ञात्वास्य सर्वस्य च हृद्यवस्थितः कृताञ्जलिं ब्रह्ममयेन कम्बुनापस्पर्शबालं कृपया कपोले। स वै तदैव प्रतिपादिताङ्गिरं दैवीं परिज्ञातपरात्मनिर्णयः तं भक्तिभावोऽभ्यगृणाद सत्वरं परिश्रुतोरुश्रवसं ध्रुवक्षितिः। ध्रुव उवाच योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। एकस्त्वमेव भगवन्निदमात्मशक्त्या मायाख्ययोरुगुणया महदाद्यशेषम् सृष्ट्वानुविश्य पुरुषस्तदसद्गुणेषु नानेव दारुषु विभावसु वद्विभासि। त्वद्दत्तया वयुनयेदमचष्टविश्वं सुप्तप्रबुद्ध इव नाथ भवत्प्रपन्नः तस्यापवर्ग्यशरणं तव पादमूलं विस्मर्यते कृतविदा कथमार्तबन्धो। नूनं विमुष्टमतयस्तव मायया ते ये त्वां भवाप्यय विमोक्षणमन्यहेतोः अर्चन्ति कल्पकतरुं कुणपोपभोग्यमिच्छन्ति यत्स्पर्शजं निरजेऽपि नृणाम्। या निर्वृतिस्तनुभृतान्तव पादपद्मध्यानाद्भवज्जनकथाश्रवणेन वा स्यात् सा ब्रह्मणि स्वमहिमन्यपि नाथमाभूत् किं त्वन्तकासि लुलितात् पततां विमानात्। भक्तिं मुहुः प्रवहतां त्वयि मे प्रसङ्गो भूयादनन्तमहताममलाशयानां येनाञ्जसोल्बणमुरुव्यसनं भवाब्धिन्नेष्ये भवद्गुणकथामृतपानमत्तः। तेन स्मरन्त्यतितरां प्रियमीशमर्त्यं ये चान्वदः सुतसुहृद्गृहवित्तदाराः ये त्वब्जनाभभवदीयपदारविन्दसौगन्ध्यलुब्धहृदयेषु कृतप्रसङ्गाः। तिर्यङ्नगद्विजसरीसृपदेवदैत्यमर्त्यादिभिः परिचितं सदसद्विशेषम् रूपं स्थविष्ठमजते महदाद्यनेकन्नातः परं परमवेद्विनयत्र वादः। कल्पान्त एतदखिलं जठरेण गृह्णन् शेते पुमान् स्वदृगनन्तसखस्तदङ्के यन्नाभिसिन्धुरुहकाञ्चनलोकपद्मगर्भेद्युमान् भगवते प्रणतोऽस्मि तस्मै। त्वं नित्यमुक्तपरिशुद्धविबुद्ध आत्मा कूटस्थ आदिपुरुषो भगवांस्त्यधीशः यद्बुद्ध्यवस्थितिमखण्डितया स्वदृष्ट्या द्रष्टा स्थितावधिमखो व्यतिरिक्त आस्ते। यस्मिन् विरुद्धगतयो ह्यनिशं पतन्ति विद्यादयो विविधशक्तय आनुपूर्व्यात् तद्ब्रह्म विश्वभवमेकमनन्तमाद्यमानन्दमात्रमविकारमहं प्रपद्ये। सत्याशिषो हि भगवंस्तव पादपद्ममाशीस्तथानुभजतः पुरुषार्थमूर्तेः। अप्येवमर्य भगवान् परिपाति दीनान् वाश्रेव वत्सकमनुग्रहकातरोऽस्मान्। मैत्रेय उवाच अथाभिष्टुत एवं वै सत्सङ्कल्पेन धीमता भृत्यानुरक्तो भगवान् प्रतिनन्द्येदमब्रवीत्।
श्रीभगवानुवाच वेदाहन्ते व्यवसितं हृदि राजन्यबालक तत्प्रयच्छामि भद्रन्ते दुरापमपि सुव्रता नान्यैरधिष्ठितं भद्रयद्भ्राजिष्णुध्रुवक्षिते यत्र ग्रहर्क्षताराणां ज्योतिषाञ्चक्रमाहितम् मेढ्यां गोचक्रवस्थास्नु परस्तात् कल्पवासिनां धर्मोऽग्निः कश्यपः शुक्रो मुनयो एव नौकसः चरन्ति दक्षिणीकृत्य भ्रमन्तो यत्सतारकाः प्रस्थिते तु वनं पित्रा दत्त्वा गान्धर्मसंश्रयः 36 रक्षिता व्याहतेन्द्रियः त्वद्भ्रातर्युत्तमे नष्टे मृगयायान्तु तन्मनाः अन्वेषन्ते वनं माता दावाग्निं सा प्रवेक्ष्यति इष्ट्वा मां यज्ञहृदयं यज्ञैः पुष्कलदक्षिणैः भुक्त्वा चेहाशिषः सत्या अन्ते मां संस्मरिष्यसि ततो गन्तासि मत्स्थानं सर्वलोकनमस्कृतम् उपरिष्टादृशिभ्यस्त्वं यतो नावर्तते गतः मैत्रेय उवाच इत्यर्चितः स भगवानतिदिश्यात्मनः पदम् बालस्य पश्यतो धाम स्वमगाद्गरुडध्वजः सोऽपि सङ्कल्पजं विष्णोः पादसेवोपसादितम् प्राप्य सङ्कल्पनिर्वाणन्नातिप्रीतोऽभ्यगात्पुरम् विदुर उवाच सुदुर्लभं यत्परमं पदं हरेर्मायाविनस्तच्चरणार्चनार्जितम् लब्ध्वाप्यसिद्धार्थमिवैकजन्मना कथं स्वमात्मानममन्यतार्थवित् मैत्रेय उवाच मातुः सपत्न्या वाग्बाणैर्हृदि विद्धस्तु तान् स्मरन् नैच्छन्मुक्तिपतेर्मुक्तिं तस्मात्तापमुपेजिवान् ध्रुव उवाच समाधिना नैकभवेन यत्पदं विदुः सनन्दादय ऊर्ध्वरेतसः मासैरहं षड्भिरमुष्य पादयोश्छायामुपेत्यापगतः पृथङ्मतिः अहो बत ममानात्म्यं मन्दभाग्यस्य पश्यता भवच्छिदः पादमूलं गत्वा याचे यदन्तवत् मतिर्विदूषिता देवैः पतद्भिरसहिष्णुभिः यो नारदवचस्तथ्यं नाग्राहिषमसत्तमः दैवीं मायामुपाश्रित्य प्रसुप्त इव भिन्नदृक् तप्येद्वितीयेऽप्यसति भ्रातृभ्रातृव्यहृद्रुजा मयैतत्प्रार्थितं व्यर्थं चिकित्सेव गतायुषी प्रसाद्य जगदात्मानं तपसा दुष्प्रसादनम् भवच्छिदमया चेहं भवं भाग्यविवर्जितः स्वाराज्यं यच्छतो मौढ्यान्मानो मे भिक्षितो बत ईश्वरात् क्षीणपुण्येन फलीकारानिवाधनः मैत्रेय उवाच न वै मुकुन्दस्य पदारविन्दयो रजोजुषस्तात भवादृशा जनाः वाञ्छन्ति तद्दास्यमृतेऽर्थमात्मनो यदृच्छया लब्धमनः समृद्धयः आकर्ण्यात्मजमायान्तं सम्परेत्य यथागतम् राजानः श्रद्दधे भद्रमभद्रस्य कुतो मम श्रद्धाय वाक्यं देवर्षेर्हर्षवेगेन धर्षितः वार्ताहर्तुरतिप्रीतो हारं प्रादान्महाधनम् सदश्वं रथमारुह्य कार्तस्वरपरिष्कृतम् ब्राह्मणैः कुलवृद्धैश्च पर्यस्तोमात्यबन्धुभिः शङ्खदुन्दुभिनादेन ब्रह्मघोषेण वेणुभिः निश्चक्रामपुरात्तूर्णमात्मजाभीक्षणोत्सुकः सुनीतिः सुरुचिश्चास्य महिष्यौ रुक्मभूषिते आरुह्य शिबिकां सार्धमुत्तमेनाभिजग्मतुः तन्दृष्टोपवनाभ्यास आयान्तन्तरसारथात् अवरुह्य नृपस्तोर्णमासाद्य प्रेमविह्वलः
परिरेभेऽङ्गजन्दोर्भ्यां दीर्घोत्कण्ठमनाश्वसन् विश्वक्सेनाङ्घ्रिसंस्पर्शहताशेषाघबन्धनम् अथाजिघ्रन्मुहुर्मूर्ध्नि शीतैर्नयनवारिभिः स्नापयामास तनयं जातोद्दाममनोरथः अभिवन्द्यपितुः पादावाशीर्भिश्चाभिमन्त्रितः न नाम मातरौ शीर्ष्णा सत्कृतः सज्जनाग्रणैः सुरुचिस्तं समुत्थाप्य पादावनतमर्भकम् परिष्वज्याह जीवेति बाष्पगद्गदया गिरा यस्य प्रसन्नो भगवान् गुणैर्मैत्र्यादिभिर्हरिः तस्मै नमन्ति भूतानि निम्नमाप इव स्वयम् उत्तमश्च ध्रुवश्चोभावन्योन्यं प्रेम विह्वलौ अङ्गसङ्गादुत्पुलकावस्रौघं मुहुरोहतुः सुनीतिरस्य जननी प्राणेभ्योऽपि प्रियं सुतम् उपगुह्य जहावाधिन्तदङ्गस्पर्शनिर्वृता पयस्तनाभ्यां शुश्रावनेत्रजैः सलिलैः शिवैः तदाभिषिच्यमानाभ्यां वीरवीरसुवो मुहुः तां शशंसुर्जनाराज्ञीं दिष्ट्या ते पुत्र आर्तिहा प्रतिलब्धश्चिरन्नष्टो रक्षिता मण्डलं भुवः अभ्यर्चितस्त्वया नूनं भगवान् प्रणतार्तिहा यदनुध्यायिनो धीरा मृत्युञ्जिज्ञुः सुदुर्जयम् लाल्यमानं जनैरेवं ध्रुवं सभ्रातरं नृपः आरोप्य करिणीं हृष्टस्तूयमानो विशत्पुरम् तत्र तत्रोपसङ्क्लृप्तैर्लसन्मकरतोरणैः सवृन्दैः कदलीस्तम्भैः पूगपोतैश्च तद्विधैः चूतपल्लववासस्रङ्मुक्तादामविलम्बिभिः उपस्कृतं प्रतिद्वारमपाङ्कुम्भैः सदीपकैः प्राकारैर्गोपुरागारैः शातकुम्भपरिच्छदैः सर्वतोऽलङ्कृतं श्रीमद्विमानशिखरद्युभिः मृष्टचत्वररथ्याट्टमार्गं चन्दनचर्चितम् लाजाक्षतैः पुष्पफलैस्तण्डुलैर्बलिभिर्युतम् ध्रुवाय पथि दृष्टाय तत्र तत्र पुरस्त्रियः सिद्धार्थाक्षतदध्यम्बुदूर्वा पुष्पफलानि च उपजह्रुः प्रयुञ्जाना वात्सल्यादाशिषः सतीः शृण्वंस्तद्वल्गुगीतानि प्राविशद्भवनं पितुः महामणिव्रातमये स तस्मिन् भवनोत्तमे लालितो नितरां पित्राण्यवसद्दिवि देववत् पयःफेन निभाः शय्यादान्ता रुक्मपरिच्छदाः आसनानि महार्हाणि यत्र रौक्मा उपस्कराः यत्र स्फटिककुड्येषु महामारकतेषु च मणिप्रदीपा आभान्ति ललनारत्नसंयुताः उद्यानानि च रम्याणि विचित्रैरमरद्रुमैः कूजद्विहङ्गमिथुनैर्गायन्मत्तमधुव्रतैः वाप्यो वैदूर्यसोपानाः पद्मोत्पलकुमुद्वतीः हंसकारण्डवकुलैर्जुष्टाश्चक्राह्वसारसैः उत्तानपादो राजर्षिः प्रभावन्तनयस्य तम् श्रुत्वा दृष्ट्वाद्भुततमं प्रपेदे विस्मयं परम् वीक्ष्योढवयसन्तं च प्रकृतीनां च सम्मतम् अनुरक्तप्रजं राजा ध्रुवं चक्रे भुवः पतिम् आत्मानं च प्रवयसमाकलय्य विशाम्पतिः वनं विरक्तप्रातिष्ठद्विमृशन्नात्मनो गतिम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे ध्रुवराज्याभिषेकवर्णनं नाम नवमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।